गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः। जातस्य त्रिपकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुदस्सवेन नामा यत्तोषव्यतितमदिः सराजवर्यः त्वत्पादे विहितमणावणं कदोऽभूत्। पापोऽपि क्षितितलपालनेयवेणः पौरात्यैः उपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् पूचक्रे तव यजनान्ययं न्यरोऽसीत्। सम्प्राप्ते हितकथनाय तापसौखे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दा वचनभरो मुनीश्वरैस्तैः साबाक्नौ शलपदसामणायिवेनः दन्नासात् कलजनभीरुकैर्मुनीन्द्रैः दन्मात्राशिरपरिरक्षिते तदङ्गे त्यक्ताके परिमदिता तदोरुतण्डात् तोर्तण्डे परिमदिते त्वमाविरासीः। विख्यातः पृथुरिति तापसोपदिष्टैः सूदातैः परिणुतभाविभूरिवीर्यः वेनात्या कबलितसम्पतं दरिद्रीम् आक्रान्तं निजधनुषा समाककार्षीः। भूयस्तां निजकुलमुख्यवत्सयुक्तै देवातैः समुचितचारुभाजनेषु अण्णादीन्यपि लक्षितानि यानि तानि स्वच्छन्दं सुरभिधनुमधुदुहस्त्वम्। आत्मानं यजति मगैस्त्वयि धृतामन् आरप्ते सततमवाचि मेधयाके स्पर्तालुः स तमक एत्यनीचवेषो हृत्वा स्वं तव धनयात् पराजितोऽभूत्। देवेन्द्रं मुहुरुति वाजिनं हरन्तं भक्नौ तं मुनिवरमण्डले जुहूषौ रुन्ताणे कमलभवे कृतोस्तमाप्तौ साक्षात् त्वं मतिरिपुमैषदा स्वयं स्वम्। तत्तत्तं वरमुपलभ्य भक्तिमेकां कङ्कान्ते विहितपदः कदाभिदेव सत्रस्तं मुनिनिवहं हितानि संसन् ऐशिष्टाः सनकमुखान् मुनीन् पुरस्तात्। विज्ञानं सनकमुखोदितं तदा नः स्वात्मानं स्वयमगमो वनान्दसेवि तत्तादृक् पृथुबपुरीश सत्वरं मे रोकौकं प्रशमय वातकेहवासिन्। गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः।